अभिवादे अहमस्मि नारायणदत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे तावत् होलिकोत्सवम् आलक्ष्य सर्वेभ्यः शुभाशयाः। आदौ पश्यामः तत्र प्रमुखाः वार्ताः। सम्पूर्णे देशे सहर्षं समाचर्यमाणः होलिकोत्सवः। राष्ट्रपतिः उपराष्ट्रपतिः प्रधानमन्त्री च देशवासिभ्यः होलीपर्वणः शुभकामनाः व्याहृतवन्तः। उत्तरप्रदेश बिहार राज्ययोः अनेकेषु नगरेषु होलिकोत्सवं शुक्रवासरीयं नमाज इत्येतदनुष्ठानं च आश्रित्य दृढा सुरक्षा व्यवस्था अस्ति कल्पिता। अनेकेषु नगरेषु प्रशासनं सर्वथा अस्ति सन्नद्धम्। तमिलनाडु राज्यस्य द्रविड मुनेत्र कडगम दलीय प्रशासन पक्षतः रूप्यकचिह्नापसारणं सम्प्रभुता क्षतिकारकम् इत्येतत् प्रतिपादितवती वित्तमन्त्रिपदासीना निर्मला सीतारामन्वर्या। तया उक्तं देशस्य एकताम् अल्पीकरोति पार्थक्यभावं च वर्धयति ईदृशः अनर्गलव्यवहारः। मनीष सिसोदिया सत्येंद्र जैन इत्येतयोः विरुद्धं भ्रष्टाचारप्रकरणस्य स्यादन्वीक्षणं राष्ट्रपतिपक्षतः सम्बद्धः आदेशः प्रदत्तं गतः। 1300-कोटिमितानां विद्यालयीयकक्षाणां निर्माणादिसन्दर्भे तयोः विरुद्धमासीत् उत्कोचारोपः। यूक्रेन देशे 30 दिवसीय युद्धविरामावध्यर्थं पुतिन् इत्यसौ सज्जः। तेन उक्तं संयुक्तराज्यामेरिकीय प्रस्तावे अस्ति सहमतिः मदीया, परन्तु केचन समयाः सन्ति मामकाः इति। ऑल इंग्लैंड बैडमिंटन चैंपियनशिप इत्येतस्यां बैडमिंटन प्रतियोगितायाम् अद्य लक्ष्यसेनः क्रीडेत् प्रागुपान्त्यचक्रीयां स्पर्धाम्। ह्यः गतविजेतारं जोनाथन क्रिस्टी इत्येतं सप्रभुत्वम् असौ पराजितवान्। साम्प्रतं वार्ताः विस्तृतीकृताः। सम्पूर्णे अपि देशे होलिकोत्सवः सहर्षं समाचर्यमाणः अस्ति। वसन्त ऋतोः आगमने सति एव असत्यस्य विरुद्धं सत्यस्य विजयप्रतीकभूतः उत्सवः एषः इति मन्यते। वस्तुतः एकतायाः सद्भावस्य च समाजे संवर्धनार्थं होलिकोत्सवः समाचर्यते। तावत् उत्सवम् एतम् आलक्ष्य राष्ट्रपतिः उपराष्ट्रपतिः प्रधानमन्त्री च देशवासिभ्यः होलीपर्वणः शुभकामनाः एक्स इत्याख्ये सामाजिकान्तर्जालपटले व्याहृतवन्तः। उत्तरप्रदेश प्रशासनेन होलिकोत्सवम् अभिलक्ष्य विशेष व्यवस्था कृता अस्ति। वाराणस्यां विधिव्यवस्था समीक्षोपवेशने मुख्यमंत्री योगी आदित्यनाथः होलिकोत्सवानुषंगेण विशेष सुरक्षोपायान् सुनिश्चेतुं विनिर्दिष्टवान्। मुख्यमन्त्रिणा उत्तम यातायात प्रबन्धनार्थं जनसम्मर्द प्रबन्धनार्थं च विशेष निर्देशाः अपि ख्यापिताः, यद्द्वारा होलिकोत्सवे अव्यवस्था न जायेत। तेन आरक्षिणः सामान्यजनैः श्रद्धालुभिः आगच्छद्भिः च जनैः सह विनयशील व्यवहारपालनार्थं निर्दिष्टमस्ति। तेन अधिकारिणः सबलमुक्ताः सन्ति यत् उत्सवादिक्रमे किं वा धार्मिकसमायोजनेषु डीजे इत्यादीनाम् उच्चकोलाहलस्तरः न भवेत्, तदर्थं विशेषतः अवधानं देयम् इति। अपरत्र सम्भलक्षेत्रं दिवसेषु एतेषु अधिकसंवेदनशीलं जातमस्ति। अद्य तावत् होलिकोत्सवस्य अथ शुक्रवासरीयस्य नमाज इत्येतस्य अनुष्ठानस्य अवसरे एतत् क्षेत्रं सर्वेषां दृष्टिपथे स्यात्। तत्र न कथमपि अप्रियस्थितिः भवेत्। एतदर्थं योगिप्रशासनं सर्वतः तत्परमस्ति। उत्सवावसरे तस्मिन् तत्र सुरक्षाव्यवस्था अत्यन्तं दृढा विहिता अस्ति। शान्तेः व्यवस्थापनार्थं तत्र 10 संख्याकानां मस्जिदस्थलानाम् आवरणं भविष्यति। तत्र सुरक्षादृष्ट्या तावत् 6 मण्डलानां 29 खण्डानां च निर्माणं विहितमस्ति। 24 होरावध्यर्थं चित्रग्राहीयन्त्राणामपि विशेषव्यवस्था तत्र उपकल्पिता। एतदतिरिच्य सर्वत्र सैन्यबलानि सन्दिग्धस्थानानां सावधानम् अवलोकनं कुर्वन्ति।
होलिकोत्सवम् अथ शुक्रवासरीयं नमाज ते तद् अनुष्ठानं च आलक्ष्य पूर्वतः एव दिल्ल्यां सुरक्षाव्यवस्थाः सुदृढाः समुपपादिताः सन्ति। दिल्ल्यां समुचितरूपेण विधिव्यवस्थानिर्वहणं यथा स्यात् तदर्थं विशेषक्षेत्रेषु ध्वजयात्राः सम्पाद्यमानाः सन्ति। एतस्मिन् विषये डीसीपी सेण्ट्रल् इत्येतत् पदम् अलङ्कुर्वाणः एम् हर्षवर्धनः न्यरूपयत् यद् विधिव्यवस्थोपपादनार्थं पर्याप्तसुरक्षाव्यवस्था विहिता अस्ति इति। एलैबोरेट सिक्योरिटी अरेंजमेंट लॉ एंड ऑर्डर को मेंटेन करने के लिए किया हुआ है। उसमें अलग अलग टीम्स हैं हमारे, जो पिकेट चेकिंग, मोटरसाइकिल पेट्रोलिंग एरिया में, फुट पेट्रोलिंग, जो ड्रोन और बाकी उस तरह के कैमरा से सर्वेलेंस करना और पब्लिक को भी साथ में जोड़ना, उसमें अमन कमेटी मीटिंग्स भी की गई हैं। तो इन सब चीज़ों से हमारा विश्वास है कि कल बिल्कुल ठीक तरीके से पीसफुली निकलेगा। और कुछ सेंसिटिव पॉकेट्स को आइडेंटिफाई करके वहाँ पर हम एडिशनल डिप्लॉयमेंट भी कर रहे हैं। ये हमारा काफ़ी लार्ज नंबर में डिप्लॉयमेंट होगा और दिल्ली पुलिस और इसके अतिरिक्त सेंट्रल पुलिस फोर्सेस का भी जो है डिप्लॉयमेंट होता है इस तरह के ओकेशंस पे, और वो प्रॉपरली किया जाएगा। अपरत्र पश्चिमबङ्गालप्रशासनेन एतस्मिन् वर्षे वीरभूमजनपदस्थस्य शान्तिनिकेतनस्य लोकप्रिय सोनाझूरी हाट इत्यत्र होलिकोत्सवे प्रतिबन्धः उपपादितः अस्ति। एतच्च आलक्ष्य विवादः उत्पन्नः। राज्यस्य विपक्षनेता भाजपानेता च शुवेन्दु अधिकारी इत्यसौ ममताप्रशासनविरुद्धं तुष्टीकरणमयीं कुत्सितां च राजनीतिं विधातुम् आरोपं विहितवान्। 25 में पहली बार होली के लिए हर थाने में मीटिंग हुआ। मीटिंग में इशू क्या है, ये दूसरा कम्युनिटी के एक स्पेशल महीना चल रहा है और इस बार होली का जो डेट वो फ्राइडे है, इसलिए आमडांगा उत्तर 24 परगना का आईसी खुला बता दिया ये रॉन्ग फॉन्ग नहीं देना चाहिए, होली फोली नहीं मनाना चाहिए, कुछ करेगा तो अरेस्ट हो जाएगा। एडिशनल एसपी बीरभूम उन्होंने बताया 10 बजे के अंदर शांति निकेतन का बसंत उत्सव इस बार खत्म कर दीजिए, इस बार फ्राइडे है, स्पेशल डे है, इसलिए इस बार आप लोग 10 बजे के बाद कुछ नहीं करना चाहिए। ये पहले बार बंगाल में हो रहा है। मनीष सिसोदिया सत्येन्द्र जैन इत्येतयोः विरुद्धं भ्रष्टाचारप्रकरणस्य अन्वीक्षणं स्यात् राष्ट्रपतिपक्षतः सम्बद्धः आदेशः तावत् प्रदत्तं गतः। 1300 विद्यालयीयकक्षाणां निर्माणादिसन्दर्भे तयोः विरुद्धम् उत्कोचारोपः अस्ति इति अवधातव्यम्। भाषात्रय विवादावधिमध्ये तमिलनाडुराज्यस्य द्रविड मुनेत्र कड्गम दलीय प्रशासनपक्षतः साम्प्रतं रूप्यकचिह्नापसारणं सम्प्रभुता क्षतिकारकम् इत्येतत् वित्तमन्त्रिपदासीना निर्मला सीतारामन्वर्या प्रतिपादितवती। तया उक्तं यत् देशस्य एकताम् अल्पीकरोति, पार्थक्यभावं च वर्धयति ईदृशः अनर्गलव्यवहारः। दिल्ली विधानसभा निर्वाचन काले भृशं ख्यापितानि प्रतिज्ञापराणि स्ववचनानि साम्प्रतं भाजपा प्रशासनेन कार्याचरणपथे समानीयमानानि सन्ति। एतदन्तर्गतं केन्द्रप्रशासनस्य आयुष्मान भारत योजना इत्येषा योजना राष्ट्रिय राजधानी क्षेत्रे कार्यान्वयनाय सर्वथा सिद्धा अस्ति। आयुष्मान भारत प्रधानमंत्री जन आरोग्य योजना इत्येतस्याः कार्यान्वयनार्थं दिल्ली प्रशासनं राष्ट्रिय स्वास्थ्य प्राधिकरणेन सह मार्च मासस्य 18 दिनाङ्के ज्ञापनपत्रे हस्ताक्षरार्थं सिद्धमस्ति। एतेन सह स्वास्थ्यागोपयोजनायाः कार्यान्वयनं 35तमे राज्ये किं वा केन्द्रशासितप्रदेशे वा जायेत। साम्प्रतं पश्चिमबङ्गालराज्यमेव तद् राज्यं यत्र योजना एषा न स्वीकृता न कार्यान्विता च। ज्ञातव्यमस्ति यत् दिल्ली प्रशासनस्य राष्ट्रिय स्वास्थ्य प्राधिकरणस्य च मध्ये सम्बद्धे सहमतिज्ञापनक्रमे केन्द्रीय स्वास्थ्यमन्त्री जेपी नड्डा इत्यसौ उपस्थितः स्यात्। वस्तुतः पूर्वम् आम आदमी पार्टी इत्येतस्य प्रशासनेन आयुष्मान भारत योजना इत्येषा दिल्ल्याम् अस्वीकृता अथ न प्रवर्तिता आसीत्।
भारतीयान्तरिक्षानुसन्धानसङ्घटनेन स्पैडेक्स इत्याख्ययोः उपग्रहयोः साफल्येन वियोजनं विहितमस्ति। एतेन सहैव चतुर्थस्य चन्द्रयानस्य कृते मार्गः प्रशस्तः जातः। भारतीयान्तरिक्षानुसन्धानसङ्घटनेन एक्स इत्याख्ये सामाजिकान्तर्जालफलके वियोजनप्रक्रियायाः एतस्याः सम्पूर्तेः घोषणा विहिता। केन्द्रीयमन्त्री जितेन्द्रसिंहः तावत् एतस्य अभियानविशेषस्य सफलताम् अभिलक्ष्य गौरवभावं प्रकटितवान् अथ प्रतिपादितवान् यत् भारतस्य भविष्यगतायाः अन्तरिक्षक्षेत्रीय महत्त्वाकाङ्क्षायाः दिशि महत्त्वपूर्णं स्थानम् एतस्य साफल्यस्य इति। एलन मस्क इत्येतस्य स्पेस एक्स इत्याख्यः समवायः भारतस्य एयरटेल जियो इति प्रमुखेण दूरभाषसमवायद्वयेन समं सहमतिं ख्यापितवान्। एतदनु एव एयरटेल इति समवायपक्षतः उक्तं गतं यत् स्पेस एक्स इत्येतस्य समवायस्य स्टारलिंक सैटेलाइट इंटरनेट सर्विस इत्याख्या उपग्रहसाध्या अन्तर्जालसेवा भारते अपि अचिरात् व्यवहृता भवेत् इति। इतः पश्चादेव जियो समवायपक्षतः अपि स्टारलिंक इत्येतेन समं स्वीयसहमतिः ख्यापितं गता। वस्तुतः सहमतिप्रख्यापनेन एतेन एयरटेल जियो इति प्रमुखं दूरभाषसमवायद्वयं ग्राहकेभ्यः अधिकोत्कृष्टम् अन्तर्जालसौविध्यं प्रापयेत् इति सबलं समाकल्यमानमस्ति। केन्द्रीयमन्त्री अश्विनी वैष्णवः तावत् एक्स इत्याख्ये सामाजिकान्तर्जालफलके तावत् सम्बद्धं सन्देशं ख्यापितवान्। स्टारलिंक भारते स्वागतमस्तु। सुदूरक्षेत्रसम्बद्धाभ्यः रेलपरियोजनाभ्यः एतत् सौविध्यम् अत्यन्तम् उपयोगि सिद्ध्येत् इति। बांग्लादेश हिंदू बौद्ध ईसाई एकता परिषद इत्येषा परिषद सबलं निरूपितवती यत् देशे अल्पसंख्याकेषु आदिवासिषु च जनेषु निरन्तरं हिंसा जायमाना अस्ति इति। परिषदनुसारेण वर्षस्य एतस्य आरम्भिके मासद्वये 92 घटनाः अभवन्, यत्र 11 हत्याः, 3 बलात्काराः, 25 मन्दिरेषु आक्रमणानि, 38 गृहेषु व्यावसायिकप्रतिष्ठानेषु आक्रमणानि, अन्याः हिंसाः च अन्तर्भवन्ति। भारतस्य गृहमन्त्रालयानुसारेण अपि गत 13 मासेषु एकाधिक-षड्विंशति संख्याकाः बांग्लादेशस्य नागरिकाः अवैधरूपेण भारतीयसीम्नि आगमनप्रयासक्रमे निगृहीताः इति। ऑल इंग्लैंड बैडमिंटन चैंपियनशिप इत्येतस्यां बैडमिंटन प्रतियोगितायाम् अद्य लक्ष्यसेनः प्रागुपन्त्यचक्रीयां स्पर्धां क्रीडेत्। ह्यः गतविजेतारं जोनाथन क्रिस्टी इत्येतम् असौ सप्रभुत्वं पराजितवान्। भारत ऑस्ट्रेलिया देशयोः मध्ये क्रीडिता वधिर्वर्गीया त्रिस्पर्धान्विता एकदिवसीय श्रृंखला भारतेन जिता। अत्र याः अपि तिस्रः स्पर्धाः जाताः ताः सर्वाः एव विजित्य भारतेन ऑस्ट्रेलिया देशः सर्वथा पराजितः। एतस्याः श्रृंखलायाः तृतीये अन्तिमे च द्वन्द्वे अपि भारतेन विजयमवाप्य एषा श्रृंखला सप्रभुत्वं स्वायत्तीकृता। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।